नमः सर्वेभ्यः। अद्य त्रयोदशमी कक्षार्थं सर्वेभ्यः स्वागतम्। वयम् एकवारं ह्यस्तनकक्षायाः पुनस्मरणं कृत्वा वयम् अग्रे सरामः। यः अस्माभिः केचन विषयाः दृष्टाः, यथा प्रथमः विषयः अद्यतन, श्वस्तन, ह्यस्तन, एते त्रयः शब्दाः, त्रीणि पदानि वयं दृष्टवन्तः। अत्र अद्यतन इत्युक्ते टुडेस्, and श्वस्तन इत्युक्ते टुमारोस्, and ह्यस्तन इत्युक्ते यस्टर्डेस्। उदाहरणम्, अद्यतन कार्याणि बहूनि सन्ति, so today's works are more, and अद्यतन वार्तां शृणोमि। तथा श्वस्तन कार्यम् अद्य करोमि, I am doing tomorrow's work today, and ह्यस्तन कार्यम् इतोपि न समाप्तं, yesterday's work was not yet completed. So एतादृशानि उदाहरणानि वयं दृष्टवन्तः। अग्रिमविषयः पुरातन, इदानीन्तन। अत्र पुरातनकाले रामः आसीत्, so in olden days the Rama was there, and इदानीन्तनकाले पुरातनकाले भारतदेशः आसीत्, इदानीन्तनकाले इण्डिया इति अस्ति। So like that, puratana means belongs to older, and idanintana means belongs to nowadays. इदानीन्तनकाले पाठशालाः, वेदपाठशालाः न सन्ति, न्यूनाः सन्ति, एवं वक्तुं वयं शक्नुमः। अनन्तरम् अग्रिमविषयः गत, आगामि। आङ्ग्लभाषया लास्ट् अनन्तरं कम्मिङ्ग् इति वक्तुं शक्नुमः। यथा गत, यदि वयम् एतयोः प्रयोगं वयं कुर्मः तदा सर्वदा कालवाचकशब्दाः एव भवन्ति। उदाहरणं दिनं, सप्ताहे, उदाहरणं गतदिने, गतसप्ताहे, गतमासे, गतवर्षे एवं भवति। तथैव आगामि इत्यस्य शब्दस्य अपि प्रयोगः एवमेव भवति। यथा आगामि मासे, आगामि दिने, आगामि वर्षे, आगामि सप्ताहे, एवं तेषां प्रयोगः भवति। अत्र गतमासे अहं बेङ्गलूरुनगरम् आगतवान्, आगामि मासे परीक्षा भविष्यति। सो एतादृशानि उदाहरणानि वयं दृष्टवन्तः। अनन्तरं यावत्, तावत्। सो अत्र एतत् पदद्वयमपि यत्र वयं क्वाण्टिटि वयं कम्पारिसन्, wherever the quantity comparison comes, तदा यावत्, तावत् इत्येतेषां प्रयोगः भवति। यथा नद्यां यावत् जलम् अस्ति तावत् जलं सरोवरे नास्ति, एवं प्रयोक्तुं शक्नुमः। अनन्तरं बालकः यावत् पठति तावत् परीक्षायां न लिखति, so how much boy reads and that much he doesn't write in the exam. सो एतादृश उदाहरणानि वयं दृष्टवन्तः। अनन्तरम् अग्रिम विषयः अस्ति यथा, तथा। आङ्ग्लभाषया as, thus एवं वक्तुं शक्नुमः। यथा कालिदासः कवितां लिखितवान् तथा अन्यः कोऽपि न लिखति। It means we are comparing the quality of Kalidasa's work with anybody else. So how Kalidasa has written the कविता, the same way others are not writing. तथैव यथा बालकः क्रीडति तथा बालिका न क्रीडति. So we can compare any two actions using यथा and तथा. यथा राजा तथा प्रजा, एवं वक्तुं शक्नुमः। अनन्तरं त्वा प्रत्ययः इति एकः विषयः अस्माभिः दृष्टः। यथा बालकः विद्यालयं गच्छति, अनन्तरं विद्यालये पाठं पठति। सो एतयोः वाक्ययोः योजनं एवं भवति। यथा बालकः विद्यालयं गत्वा पाठं पठति, अत्र गच्छति इत्यस्य शब्दस्य परिवर्तनं भवति,
गच्छति इत्यस्य शब्दस्य गत्वा इति रूपं भवति। अतः बालकः विद्यालयं गत्वा पाठं पठति। यत्र कार्यद्वयं भवति तत्र एतादृशानि रूपाणि उपयोक्तुं शक्नुमः वयं। अनन्तरम् अस्मिन् विषये वयम् अद्यापि किञ्चित् चर्चां वयं कुर्मः। अग्रिमविषयः अस्ति स्मा। स्मा सामान्यतया आङ्ग्लभाषया पास्ट् कण्टिन्यूस् टेन्स् इति वक्तुं शक्नुमः। उदाहरणं यः वयं दृष्टवन्तः यदा अहं देवालयं गतवान् तदा बालकाः श्लोकं वदन्ति स्म। सो अत्र बालकः श्लोकं वदति, इट्स् अ प्रेसेंट टेन्स, and बालकः श्लोकं वदति स्म, it becomes past continuous tense. So whenever we add sma at the end, it becomes past continuous tense. So यदा अहं देवालयं गतवान् तदा बालकः श्लोकं पठति स्म, पूजा चलति स्म, अर्चकः अर्चयति स्म, अनन्तरं गायकः गायति स्म। एवं वयं प्रयोक्तुं शक्नुमः। अनन्तरं एते सर्वे विषयाः अपि अभ्यासपुस्तके एतेषु पुटसङ्ख्यासु अस्ति इति वयं सन्ति इति दृष्टवन्तः। सो दिस् इस् वाट् वी हाव् स्टडीड् इन् द यस्टर्डेस्। अत्र अद्यापि एकवारं त्वा प्रत्ययस्य विषये किञ्चित् चर्चां कृत्वा वयम् अग्रिमविषयान् वयं पश्यामः। अतः त्वा प्रत्ययः वयं पूर्वमेव जानीमः, यत्र वाक्यद्वयं भवति तयोः योजनार्थं त्वा प्रत्ययः भवति। अत्र नियमः कः इत्युक्ते द्वयोः वाक्योः अपि कर्ता एकः एव। अत्र प्रथमः वाक्यमस्ति बालकः विद्यालयं गच्छति, बालकः पाठं पठति। अत्र कार्यद्वयं क्रियाद्वयम् अस्ति, गच्छति अनन्तरं पठति। परन्तु क्रियाद्वयमपि बालकः एव करोति। यत्र बालकः विद्यालयं गच्छति सः बालकः एव पाठं पठति। अतः यत्र कर्ता एकः एव भवति तस्मिन् समये एव त्वा प्रत्ययस्य प्रयोगः भवति। सो अन्य उदाहरणं दास्यामि। बालकः विद्यालयं गच्छति, शिक्षकः पाठं पाठयति। सो द फर्स्ट सेंटेंस इज बालकः विद्यालयं गच्छति, बॉय गोes to school, and शिक्षकः पाठं पाठयति, teacher teaches the lesson. So here though we have two actions, teaching and as well as going, but the person who is doing is different. Like first one is done by बालकः, द्वितीय वाक्ये शिक्षकः. In the second sentence it is शिक्षकः. So we cannot use त्वा प्रत्यय. So at this point I didn't mention yesterday's class. So both karta should be same. Both the person or the people who does the action, who does the both action should be same. That's one name. And this can be used with any number. Basically ekavachanam va, bahuvachanam va, athwa prathama first person or second person or whoever it may be, you can use these forms. So atra balakaha vidyalayam gacchati, balakaha patham patati. अत्र गच्छति, अत्र अन्यः नियमः अस्ति, प्रथमवाक्यस्य क्रियायाः अनन्तरं द्वितीयवाक्यस्य क्रिया भवति। यथा तथा भवति तस्मिन् समये एव त्वा प्रत्ययस्य रूपम् उपयोक्तुं वयं शक्नुमः। प्रथमः नियमः कर्ता समानः, द्वितीयः नियमः प्रथमक्रियायाः अनन्तरं द्वितीयक्रिया. So there are only two rules. First rule is both doer of both the action should be same, and the second action should happen after the first action. So both actions cannot happen simultaneously. So यदा तथा भवति तर्हि त्वा प्रत्ययस्य रूपं प्रयोक्तुं वयं शक्नुमः। अत्र बालकः एव कार्यद्वयमपि करोति, अनन्तरं गच्छति, गमनानन्तरं
पाठं पठति. So here there is no simultaneous action. First he goes to the school, then he reads the lessons. अतः बालकः विद्यालयं गत्वा पाठं पठति. So here wherever the previous action or any, if you have multiple sequence of actions, all actions will get this twa pratyaya roopam and the last action will remain the same. So for example, balakah vidyalayam gatva पाठं पठित्वा जलं पिबति इति वाक्यम् अस्ति. So he goes to school, he reads the book, he reads the lessons and he drinks the water. अत्र तथैव बालकः विद्यालयं गत्वा जलं पीत्वा पाठं पठित्वा श्लोकं वदति. So here we have four kriyas. First kriya is gatva, he goes, and second kriya is pītva, drinks, and the third kriya is patitva, reads, and fourth kriya is likhati, shlokam likhati. So there are four kriyas. All kriyas before the last kriya will have these forms, and only last kriya, last verb will remain the same. And the next thing we have seen, these form will not change according to the gender or according to the tense or according to the number and according to the person, first person or second person. It may be anything, you can use the same form. And anya udaharanam asti, vayam natakam pashyamaha, vayam griham agacchamaha. अत्र एतयोः वाक्यम् अत्र अस्ति, वयं नाटकं दृष्ट्वा गृहं आगच्छामः. After seeing the natakam, we'll come to home. So that is the meaning here. अत्र इदानीं यः वयं वाक्यद्वयस्य योजनं कृतवन्तः, अद्य वयं बहूनां वाक्यानां योजनं वयं कुर्मः. केवलं क्रियाद्वयमेव मास्तु, क्रियात्रयं चतुष्टयं वयं स्वीकुर्मः. यथा बालकः विद्यालयं गत्वा जलं पीत्वा पाठं पठित्वा श्लोकम् उक्त्वा कथां लिखति. सो तथा वयं प्रयत्नं कुर्मः अद्य. सद्य भवन्तः किं किं कृतवन्तः तान् सर्वान् अपि एकेन वाक्येन वक्तुं शक्नुवन्ति. अहं प्रातः उत्थाय स्नानं कृत्वा पूजां कृत्वा अल्पाहारं स्वीकृत्य कार्यालयं गत्वा भोजनं खादित्वा सायंकाले गृहम् आगत्य भोजनं कृत्वा निद्रां कृतवान्. So we can say like that, a single sentence which covers entire actions. अत्र अद्यतन विषयः अस्ति बन्धुवाचकाः शब्दाः. The words which we use to specify the relationships. We'll be seeing a couple of words. We already know few words like mata, pita, putraha, putri, pautraha. So few words we already knew, but along with that there are few other words we'll learn, and there are a lot of such words you can find, but for today's session I'll be covering a little bit of them. So अत्र एकः अस्ति, तस्य नाम नारायणः इति. नारायणः, एतस्य पुरुषस्य नाम नारायणः. तस्य अग्रजः, एल्डर् ब्रदर्, अग्रजः अस्ति माधवः. अग्रजः इत्युक्ते एल्डर् ब्रदर्, माधवः अस्ति. अनन्तरं नारायणस्य अग्रजा अस्ति माला. अग्रजः एल्डर् ब्रदर्, अग्रजा एल्डर् सिस्टर्. अत्र नारायणस्य अग्रजः माधवः, नारायणस्य अग्रजा माला. तथैव माधवस्य अग्रजा माला, माधवस्य अनुजः नारायणः. अत्र अनुजः इस् यङ्गर् ब्रदर्, अनुजः यङ्गर् ब्रदर्, अनुजा यङ्गर् सिस्टर्. अनन्तरं माला, मालायाः अनुजः माधवः, मालायाः अनुजः नारायणः.
अत्र अग्रजः अग्रजा, अनुजः अनुजा. So these are the four relative sentences. And एतेषां माता पितरौ स्तः. पितुः नाम गोविन्दः, मातुः नाम गौतमी. अत्र नारायणस्य पिता गोविन्दः, नारायणस्य माता गौतमी. तथैव माधवस्य पिता गोविन्दः, माधवस्य पिता माता गौतमी. मालायाः पिता गोविन्दः, मालायाः माता गौतमी. अत्र गोविन्दस्य पत्नी गौतमी, गौतम्याः पतिः गोविन्दः. अत्र पत्नी पतिः, सो वैफ् अण्ड् हस्बेण्ड्. तथैव अत्र लता अस्ति. नारायणस्य पत्नी लता, लतायाः पतिः नारायणः. तथैव लतायाः अनुजा अस्ति सीता. लतायाः अनुजा, द यंगर् सिस्टर्. लतायाः अनुजा अस्ति सीता. लतायाः अनुजः अस्ति महेशः. तथैव सीतायाः अग्रजा अस्ति लता. सीतायाः अनुजः अस्ति महेशः. अत्रापि अग्रजः अग्रजा, अनुजः अनुजा. अनन्तरम् एतेषां मातापितरौ नरसिंहः गिरिजाम्बा इति. अत्र लतायाः पिता नरसिंहः, लतायाः माता गिरिजाम्बा. तथैव सीतायाः पिता नरसिंहः, सीतायाः माता गिरिजाम्बा. महेशस्य पिता नरसिंहः, महेशस्य माता गिरिजाम्बा. सो माता पिता वयं जानीमः. अनन्तरं माधवस्य पत्नी गौरी, माधवस्य पत्नी गौरी. अनन्तरं मालायाः पतिः कृष्णः, मालायाः पतिः कृष्णः. तथैव सीतायाः पतिः गोपालः अत्र. अनन्तरं महेशस्य पत्नी ईश्वरी. अनन्तरम् अत्र नारायणस्य पुत्रः केशवः, लतायाः पुत्रः केशवः, नारायणस्य पुत्री सुमा, लतायाः पुत्री सुमा. सो वयं एते विषयाः वयं जानीमः. अग्रे गमनात् पूर्वम् अत्र कोऽपि प्रश्नः अस्ति चेत् वयं स्पष्टीकृत्य वयम् अग्रे गच्छामः. So along with these relations like putraha, mata, pita, putri, so we have certain other relationships. We'll also see those things now. The first one we know already, mata, pita, mother and father. Udaharanam Narayanasya pita Govindaha, Narayanasya mata Gautami. Tathaiva Latayaha pita Narasimhaha, लतायाः माता गिरिजाम्बा. So mata pita we know. The next thing is patihi patni. We know patihi husband and patni wife. And agrima vishayah putraha putri. So vayam janimah atra govindasya putraha narayanah, narayanasya putraha keshavah. Tathaiva narasimhasya putri lata, latayaah putri suma. So we know that relationships. Putraha is a son and putri is the daughter. And agrima vishayah pitamaha pitamahi. Pitamaha itukte atra keshavah asti. अत्र केशवः अस्ति. केशवस्य पिता नारायणः, नारायणस्य पिता गोविन्दः. अत्र केशवस्य पितामहः गोविन्दः इत्युक्ते पितुः पिता.
अत्र पिता नारायणः, नारायणस्य पिता गोविन्दः, अत्र केशवस्य पितामहः गोविन्दः, इट्स् अ ग्राण्ड् फादर्, दट् टु एस्पेशलि थ्रू फादर् सैड्. तथैव सुमायाः पितामहः गोविन्दः. अनन्तरं पितामही इस् अ ग्राण्ड्मदर्, लैक् अत्र केशवस्य पितामही गौतमी, सुमायाः पितामही गौतमी. अत्र पितामहः पितामही both means grandfather and grandmother from the father's side. And तथैव मातामहः मातामही, अत्र मातामहः मातामही is also grandfather and grandmother on the mother's side. उदाहरणं केशवस्य माता लता, मातुः पिता नरसिंहः. अत्र केशवस्य मातामहः नरसिंहः, केशवस्य मातामही गिरिजाम्बा. तथैव सुमायाः मातामहः नरसिंहः, सुमायाः मातामही गिरिजाम्बा. वयं जानीमः. अनन्तरम् अग्रिमविषयः पौत्रः पौत्री. अत्र गोविन्दः अस्ति, गोविन्दस्य पुत्रः नारायणः, नारायणस्य पुत्रः केशवः. अत्र गोविन्दस्य पौत्रः केशवः, इट्स् अ ग्राण्ड्सन्. तथैव गौतम्याः पौत्रः केशवः. अनन्तरं पौत्री इत्युक्ते ग्राण्ड् डाटर्. गोविन्दस्य पौत्री सुमा, गौतम्याः पौत्री सुमा. सो पौत्रः केशवः, पौत्री सुमा. So grandson and granddaughter for Govindah, Gautami. And here the thing to note here is Pautraha Pautri, it is for the father's side. It's basically Putrasya Putraha Pautraha, Putrasya Putri Pautri. So son is Pautraha, son's daughter is Pautri. It's not daughter's son or daughter's daughter. So anya padamasi dauhitraha. Dauhitraha means putriyaha putraha dauhitraha. Udaharanam Narasimha asti, Narasimhasya putri asti Lata, Latayaha putraha asti Keshavaha. Ataha atra Narasimhasya dauhitraha Keshavaha. तथैव गिरिजाम्बा अस्ति, गिरिजाम्बायाः दौहित्री सुमा. एवं भवति. अनन्तरं मातुलः. अत्र मातुलः इत्युक्ते केशवस्य माता लता, लतायाः सहोदरः महेशः. अत्र केशवस्य मातुलः महेशः. अत्र मातुः सहोदरः मातुलः. तथैव मातुलस्य पत्नी मातुलानी. उदाहरणं केशवस्य मातुलानी ईश्वरी. अत्र केशवस्य मातुलः महेशः, केशवस्य मातुलानी ईश्वरी. तथैव सुमायाः मातुलः महेशः, सुमायाः मातुलानी ईश्वरी. So here this matulani is for maternal uncle and auntie. And tathaiva bhagineyah. Atra bhagini ityukte sister iti artah. Bhagini means sister. Here सीतायाः भगिनी लता, लतायाः पुत्रः केशवः. अत्र सीतायाः भागिनेयः केशवः, सीतायाः भागिनेयी सुमा, भागिनेयः भागिनेहि. सीतायाः भागिनेहि केशवः, सीतायाः भागिनेहि भागिनेयः केशवः,
बाहिनेहि के सुमा। अनन्तरं भ्रातृजः भ्रातृजा। भ्राता इत्युक्ते सहोदरः इति अर्थः। सो बाहिनेयः मीन्स् सिस्टर्स् सन् इस् बाहिनेयः, सिस्टर्स् डाटर् इस् बाहिनेयि। तथैव भ्रातृजः इस् ब्रदर्स् सन् and भ्रातृजा ब्रदर्स् डाटर्। अत्र माधवः, माधवस्य भ्राता अस्ति नारायणः, माधवस्य भ्रातृजः केशवः, माधवस्य भ्रातृजा सुमा। अत्र माधवस्य भ्रातृजः केशवः, माधवस्य भ्रातृजा सुमा। And next one is श्वशुरः श्वश्रुः। श्वशुरः means father-in-law, श्वश्रुः is mother-in-law. श्वशुरः उदाहरणं लतायाः श्वशुरः गोविन्दः, लतायाः श्वश्रुः गौतमी। लतायाः श्वशुरः गोविन्दः, लतायाः श्वश्रुः गौतमी। तथैव नारायणस्य श्वशुरः नरसिंहः, नारायणस्य श्वश्रुः गिरिजाम्बा। नारायणस्य श्वशुरः नरसिंहः, नारायणस्य श्वश्रुः गिरिजाम्बा। तथैव जामाता स्नुषा। उदाहरणं नरसिंहस्य जामाता नारायणः। सो जामाता मीन्स् सन् इन् लॉ, नरसिंहस्य जामाता नारायणः, गिरिजाम्बायाः जामाता नारायणः। तथैव स्नुषा इत्युक्ते डाटर् इन् लॉ, यथा गोविन्दस्य स्नुषा लता, गौतम्याः स्नुषा लता। अनन्तरं गोविन्दस्य स्नुषा गौरी, गौतम्याः स्नुषा गौरी। अनन्तरं नरसिंहस्य स्नुषा ईश्वरी। एवं वक्तुं शक्नुमः। अनन्तरं श्यालः। अत्र नारायणः अस्ति, तस्य पत्नी लता अस्ति, लतायाः सहोदरः महेशः अस्ति, अनुजः। अत्र नारायणस्य अनुजः महेशः, क्षम्यतां, नारायणस्य श्यालः महेशः। एवं भवति। अनन्तरं देवरः। लता अस्ति, लतायाः देवरः माधवः, लतायाः देवरः माधवः। अनन्तरं ननान्दा इत्युक्ते लतायाः ननान्दा माला, लतायाः ननान्दा माला। अत्र देवरः इत्युक्ते हस्बेण्ड्स् ब्रदर् and ननान्दा इत्युक्ते husband's sister. So we will be focusing only these relationships for now. So there you may find lot of more relationships when you read any stories or anything in Sanskrit. But for now, just for introduction, we'll just stick to these relationships. If you have any questions, you can ask me now. अत्र अद्यतन अग्रिमविषयः अस्ति रुचिवाचकाः शब्दाः। वयं जानीमः षट् रुचयः सन्ति इति। रुचिवाचकाः शब्दाः मीन्स् द वर्ड्स् विच आर् यूस्ड टु से द टेस्ट, विच यूस्ड टु कन्वे द मीनिंग ऑफ टेस्ट, दे आर् कॉल्ड रुचिवाचकाः शब्दाः। सो वयं जानीमः षट् रुचयः सन्ति। सो वी नो दैट देयर आर् 6 टेस्ट्स। सो तेषां नामानि वयम् इदानीं पश्यामः। प्रथमम् अस्ति लवणं। लवणं मीन्स् साल्ट्, and लवणस्य रुचिः लवणः, लवणः लवणस्य रुचिः। अनन्तरं चाकलेहः, चाक्लेट्, चाकलेहः अस्ति, चाकलेहस्य रुचिः मधुरः, मधुरः
is sweet and lavanaha is salt. It's maduraha means it's just a taste. Taste of sweetness is maduraha. Samskrita bhasha madura bhasha. So that means sweet language. And tathaiva agrimam asti जम्बीरम् इत्युक्ते लेमन्. जम्बीरस्य रुचिः आम्लः. आम्लः इस् the taste of lemon. And अग्रिमविषयः मरीचिका. मरीचिकायाः रुचिः कटुः. कटुः is a spicy. अनन्तरं कारवेल्लम. The bitter gourd is called as कारवेल्लम. कारवेल्लस्य रुचिः तिक्तः. कारवेल्लस्य रुचिः तिक्तः. अनन्तरं आम्लकम्. आम्लकस्य रुचिः कषायः. अत्र पुनः एकवारं लवणस्य रुचिः लवणः. चाकलेहस्य रुचिः मधुरः. जम्बीरस्य रुचिः आम्लः. मरीचिकायाः रुचिः कटुः. कारवेल्लस्य रुचिः तिक्तः. आम्लकस्य रुचिः कषायः. अनन्तरम् अग्रिमविषयः अस्ति कीदृश ईदृश तादृश. So we are seeing couple of words like yavat, tavat, yatha, tatha, yada, tada, and similarly there is one more set of words kidrisha, idrisha, tadrisha. It means it specifies the kind or type of a particular object which we are looking for. Example, we'll just understand with examples. Balika kidrisha panchalikam ichchati. Balika panchalikam ichchati. She likes toys. And Balika kidrisha panchalikam ichchati. Boy likes what kind of toys. The girl likes what kind of toys the girl like. And tateva answer would be Balika tadrusha panchalikam ichchati. She likes that kind of toys. So tadrusha means that kind of. Kidrisha means which kind of. And tateva balika idrisha panchalikam ichchati. She likes this kind of toys. So you can point out something and I want that kind of book or that kind of bag or that kind of sari. So in those cases you can use tadrusha and this kind of sari or this kind of book or this kind of table, any object like that, you can say idrisha you can use. And similarly which kind of, if you want to ask, you can ask with कीदृशः. उदाहरणं बालिका कीदृश पाञ्चालिकाम् इच्छति. बालिका तादृश पाञ्चालिकाम् इच्छति. बालिका ईदृश पाञ्चालिकाम् इच्छति. तथैव अग्रिम उदाहरणमस्ति भवती कीदृश शाटिकां क्रीणाति. भवती शाटिकां क्रीणाति. You are buying the saree. भवती कीदृश शाटिकां क्रीणाति. What kind of saree you are buying. And तथैव भवती तादृश शाटिकां क्रीणाति. You are buying that kind of saree. And भवती ईदृश शाटिकां क्रीणाति. You are buying this kind of saree. And तथैव अग्रिम उदाहरणमस्ति भवतः समीपे कीदृश लेखनी अस्ति. With you what kind of pen do you have. And भवतः समीपे ईदृश लेखनी अस्ति. अत्रापि क्वेश्चन अपि we can make the question also like भवतः समीपे ईदृश लेखनी अस्ति वा. Do you have pen like this. And तथैव भवतः समीपे तादृश लेखनी अस्ति वा. Do you have pen like that or like this or like that. So ईदृश means like this or like this kind of or like this type of. And similarly तादृश means that kind of, like that or that kind of or that type of. And similarly कीदृश means which type or which kind of. So these are the meanings for these three things: कीदृश, ईदृश, तादृश. So that's it for today. And अद्यतन कक्षायाः संक्षेपः
The summary of today is त्वा प्रत्ययस्य विषये किञ्चित् काचित् चर्चां वयं कृतवन्तः. उदाहरणं बालकः विद्यालयं गत्वा पाठं पठति, तथैव बालकः विद्यालयं गत्वा पाठं पठित्वा श्लोकम् उक्त्वा कथां लिखित्वा गृहम् आगच्छति. So we have seen we came to know how to make longer sentences also. तथैव बन्धुवाचकशब्दाः माता पिता दौहित्रः दौहित्री पुत्रः पुत्री पौत्रः पौत्री bhagineyaha bhagineyi. So all these sentences which means the relationships we have seen. And ruchivachakaah shabdaah katuhu tiktaha lavanaha maduraha amlaha kashayah. So we have seen shat ruchayah. Anantaram kidrusha tadrusha idrusha. So we have seen these three sentences using these three words, like which means the kind or type. Example, kidrusha panchalikam ichchati, balika tadrusha panchalikam ichchati, balika idrusha panchalikam ichchati. So we have seen the examples like this. Astu dhanyavadah. Vayam agrimakakshayam vayam milamah. Thanks for attending the session. Let's all meet again in the next session. Thank you.